यदन्नेनातिरोहते एतावानस्य महिमा अथोऽज्यायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादोर्ध्व उदय पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वं व्यक्रामते शासनानशने अभि तस्माद् विराट जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमदो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्मयुग्मशरद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमिदकृताः देवा यज्ञं तन्वानाः अभद्रन् पुरुषं पशुं तयज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च जगे तस्माद्यज्ञात् सर्वहुतः संभृतं पृषदाज्यम् पशोगुस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्याच्चगे तस्माद्यज्ञात् सर्वहुतः ऋचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त एके चोभयाततः गावो जज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं व्यददुः कतिदा व्यकल्पयन् मुखं किमस्य कौ बाहु कावोरोपादावुच्येते ब्राह्मणोऽस्य मुखम् बाहुराजन्यकृतः ओरो तदस्य यद्वैत्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोद्यौ समवर्तत पद्भ्याम्भूमिर्दिशश्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रदिशश्च तस्रः तमेवं विद्वानमृत इह भवति नान्यपन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्या सन्ति देवाः अद्य सम्भूतपृथिव्यैरथाच्च विश्वकर्मणः समवर्तताधि ॐ शान्ति शान्ति शान्तिः।
Om Sri Sai Ram. Beloved Bhagavan, your devotees from Latin America have come to your divine physical presence to express to you our love, devotion, and gratitude. The theme of our audience presentation is the Sai Ideal Life. Let's go with Sai. We pledge to you to keep you always in our hearts. Swami, we pray for your blessings so we can become better instruments in your divine mission. You make us so happy, beloved Bhagavan. Jai Sai Ram. The countries participating in this program are 12 countries from Latin America, Argentina, Brazil, Mexico, El Salvador, Colombia, Ecuador, Haiti, Guadalupe, Uruguay. Sai Ram.